सत्वोद्रेकात् अखण्डस्वप्रकाशानन्दचिन्मयः वेद्यान्तरस्पर्शशून्यो ब्रह्मास्वादसहोदरः ब्रह्मास्वादसहोदरः इत्येतावत्पर्यन्तम् आगतं। ब्रह्मास्वादः ब्रह्मानन्दः तत्सहोदरः लोकोत्तरचमत्कारप्राणः लोकोत्तरचमत्कारः एव प्राणः यस्य सः लोकोत्तरचमत्कारः एव प्राणः प्राणः नाम सारभागः लोकोत्तरचमत्कारप्राणः लोकोत्तरचमत्कारः प्राणः अत्यन्तं सारभागः अस्ति यस्य सः अर्थात् रसस्य प्राणः अत्यन्तप्रधानभागः भवति लोकोत्तरचमत्कारः लोकचमत्कारः लोकजीवने भवति लोकोत्तरचमत्कारः रसे भवति अत एव सामान्यजीवने पत्नीत्यागादिप्रसङ्गः आस्वाद्यः न भवति यदि शत्रुः अस्ति तर्हि शत्रोः दुःखम् आस्वाद्यं भवति शत्रोः सुखम् आस्वाद्यं न स्यात् किन्तु काव्ये इष्टजनस्य रामादेः पत्नीत्यागः अपि आस्वाद्यः भवति तेनैव ज्ञायते अत्र विद्यमानः चमत्कारः भिन्नः अत्र आस्वादप्रकारः भिन्नः लोकजीवने आस्वादप्रकारः भिन्नः अन्यथा श्रीरामादीनां पत्नीत्यागप्रसङ्गं पुनः दृष्ट्वा एन्जाय्मेण्ट् कर्तुं जनाः न इच्छन्ति दुःखमयकाव्यान्येव लोके न स्युः हरिश्चन्द्रादीनां जीवनं पूर्णं दुःखमयं दृश्यते वाल्मीकिरामायणं तु प्रतिपदं तद्दुःखमयमस्ति ईदृशं लोके न तिष्ठेत् यदि दुःखमेव अनुभूयते सामान्यतः लोकद्वारा पश्यामश्चेत् दुःखजनकाः प्रसङ्गाः एव वाल्मीकिरामायणादिषु अस्ति किन्तु तस्य आस्वादनं कुर्वन्ति जनाः तेन कविशब्द उपस्थापिताः पदार्थाः तत्र लोके यथा अस्माभिरनुभूयन्ते तथा तु नानुभूयन्ते इति तु स्पष्टम् अनुभवः भिन्नः अत एव लोकोत्तरत्वं तस्य सिद्ध्यति लोकोत्तरत्वम् एव अस्य प्राणः रसस्य प्राणः भवति लोकोत्तरचमत्कारप्राणः रसः सः कैश्चित् प्रमातृभिः स्वाकारवत् अभिन्नत्वेन आस्वाद्यते अयं रसः कैश्चित् प्रमातृभिः प्रमाता नाम सहृदयः कैश्चिदेव सहृदयैः स्व आकारवत् अभिन्नत्वेन यथा अस्माकं स्वरूपम् अभिन्नत्वेन अनुभूयते मोक्षकाले मोक्षे प्राप्ते सति स्वरूपभेदः न भवति अहमन्यः सः अन्यात् तदन्यत् इत्यादि भेदः न भवति तथा एव रसः अपि स्वानुभवतः भिन्नः न भवति स्वशब्देन आत्मा उच्यते आत्मानुभवतः भिन्नः न भवति रसः अभिन्नत्वेन अनुभूयते रसानुभवक्षणे अहमन्यः मया आस्वादः प्राप्यते इति भेदस्तरः न तिष्ठति अभेदः अहम् एव तत्र अनुभूयते अहं केन अनुभूयते अहम् अनुभूयते तथा अस्ति स्वाकारवत् स्वाकारमोक्षादिकाले यथा स्वाकारस्वरूपमित्यर्थः मोक्षकाले यथा अभेदेन अनुभूयते इदानीं तु तथा नास्ति अस्माकं मया सुखं प्राप्तम् इति उच्यते मया सुखं प्राप्तम् इति उच्यते चेत् मत्तः सुखं भिन्नम् इति स्थितम्
किन्तु मोक्षे अहमन्यः आनन्दः अन्यः इति पृथक् न भवति, अहमेव आनन्दः इति भवति। तद्वदत्रापि रसानुभवक्षणेऽपि रसः अहमित्येव अनुभूयते, अहमेव आनन्दरूपी। तत् कारणम् अग्रे वयं पश्यामः। अयं रसः सत्त्वोद्रेकादेव एवम् अखण्ड सुप्रकाशानन्दचिन्मयः अयं सुप्रकाशः भवति, वेद्यान्तरस्पर्शशून्यः, पदार्थान्तरस्पर्शः अपि तत्र नास्ति, ब्रह्मास्वादसहोदरः अस्ति, लोकोत्तरचमत्कारप्राणः अयम्, अयं कैश्चिदेव प्रमात्र सर्वैः न सिद्ध्यति। तथा तादृश रसानुभवः सर्वैः प्राप्तुं न शक्यते, किञ्चित् किञ्चित् प्राप्यते किन्तु तथा प्यूर् न भवति। रसाधिकारिणः सर्वे न सन्ति लोके, यथा सर्वे मोक्षाधिकारिणः न सन्ति। ब्रह्मास्वादसहोदरः इति यद् गौरवेण उच्यते तथा रसानुभवः बहुभिः न प्राप्यते। केचन अभिनवगुप्तः, आनन्दवर्धनः, शङ्कराचार्यः, तादृशाः प्राप्नुयुः प्रायः। अस्माभिः किञ्चित् मलिनरसः अनुभूयते, अत्यन्तशुद्धरसः, यतो हि अस्माकम् अन्तःकरणं तावत् परिष्कृतं नास्ति। तस्मात् कैश्चित् प्रमात्रभिः अनुभूयते इति वदति। पुनः ये सहृदयाः न भवन्ति तेषां तु अवश्यं रसानुभवः अपि न भवति, असहृदयानां रसानुभवः न भवति। जरन्मीमांसकाः, जरन्नैयायिकाः, तेषां रसानुभवः न भवति। रजस्तमोभ्याम् अस्पृष्टं मनः सत्त्वमिहोच्यते। अत्र सत्त्वशब्दस्य विशिष्य अर्थं व्याख्यातः, विशिष्य वक्तव्यमस्ति इति कारणात् व्याख्यातः, आवश्यकता नास्ति। अत्र सत्त्वोद्रेकात् इत्युक्तवान् प्रथममेव, तत्र सत्त्वशब्दस्य सत्त्वगुणः इति अर्थस्तु मया उक्तः पूर्वं, दर्पणकारत्र स्पष्टीकरणं ददाति। अतः सत्त्वशब्देन सत्त्वगुण एव सर्वत्र गृह्यते, किन्तु अत्र मया किञ्चित् पारिभाषिकशब्दरूपेण स्वीक्रियते। रजस्तमोभ्याम् अस्पृष्टं मनः सत्त्वम् इह उच्यते, रजोगुणेन तमोगुणेन च अस्पृष्टं मनः सत्त्वम् इत्युच्यते। अर्थात् केवलसत्त्वगुणाक्रान्तं मनः रजसा तमसा च अस्पृष्टं, केवलसत्त्वगुणमयं मनः सत्त्वम् इति अत्र स्वीकरणीयः। योगशास्त्रे सत्त्वप्रधाना बुद्धिः सत्त्वगुणप्रधाना बुद्धिः बुद्धिसत्त्वम् इति व्यवह्रियते। बुद्धिसत्त्वं सत्त्वगुणप्रधानबुद्धिः बुद्धिसत्त्वं, तथैव सात्विकी बुद्धिः इति वक्तव्ये बुद्धिसत्त्वं, व्यासभाष्ये तथैव बुद्धिसत्त्वं। रजस्तमोभ्याम् अस्पृष्टं मनः इह सत्त्वम् उच्यते। रसानुभवे तथा भवति, सत्त्वगुण एव मनसि यदा अत्यन्तम् आधिक्येन तिष्ठति तदा आनन्दः एव भवति, सत्त्वस्य कार्यम् आनन्दः। इत्युक्तप्रकारः बाह्यमेयविमुखतापादकः कश्चित् आन्तरोधर्मः सत्त्वम्, रजस्तमोभ्याम् अस्पृष्टं मनः सत्त्वमिमोच्यते इत्युक्तप्रकारः।
अयं ग्रन्थकारः यत् अत्र मुद्रणकर्ता यः अयं सम्यक् नास्ति एषः किं कृतवान् स्वाकारवदभिन्नत्वेन आयमास्वाद्य ते रसः रजस्तमोऽभ्यामस्पृष्टं मनःसप्तम्योच्यते इति कारिकारूपेणैव दत्तवान् तथा अस्ति खलु भवतां ग्रन्थे नास्ति हा एषः तथा दत्तः कारिकारूपेणैव ददाति वस्तुतः दर्पणकारकृतकारिका न भवति केनचित् पूर्वपण्डितेन उक्तम् एवमुक्तप्रकारेण रजस्तमोभ्याम् अस्पृष्टं मनःसत्त्वमिहोच्यते इत्युक्तप्रकारेण इति अयं ग्रन्थ मुद्रणकर्ता किं कृतवान् अखण्डकारिका इति गृहीत्वा मुद्रणं कृतं तथा नास्ति इत्युक्तप्रकारः बाह्यमेय विमुखतापादकः कश्चन अन्तरोधर्मः सत्त्वम् दर्पणकारः इदानीम् अत्यन्तं स्पष्टं कथयति बाह्यमेय विमुखता आपादकः बाह्यमेयाः नाम बाह्यपदार्थाः ततः विमुखता आपादक वैमुख्य जनक विमुखता नाम निवृत्ति इत्यर्थः खलु आभिमुख्यम वैमुख्यम बाह्य पदार्थतः निवृत्ति जनक प्रवृत्ति जनक न निवृत्ति जनक कश्चन आंतरः धर्मः अस्माकं अंतःकरणस्य धर्मः आंतरः इन्नर अंदर का आंतरः धर्मः तस्य सत्त्वम् इति नाम सत्त्वगुणाविर्भावे जाते सति बाह्यपदार्थतः निवृत्तिः अस्माकं लभ्यते केवलं स्वस्मिन् तिष्ठति तस्मात् बाह्यपदार्थ विमुखतापादक विमुखता आपादकः आपादकः उत्पादकः निष्पादकः इत्यस्मिन् अर्थे बाह्यपदार्थेभ्यः पूर्णतया निवृत्तिजनकः कश्चित् आन्तरः अस्माकम् अन्तः अन्तःकरणे जायमानः कश्चन धर्मः गुणविशेषः तस्य सत्त्वम् इति नाम तस्य उद्रेकः तस्य उद्रेकः इति शब्दस्य कः भावः रजस्तमसि अभिभूय आविर्भावः रजः पुनः तमः रजश्च तमश्च रजस्तमसि द्विवचने प्रयोगः एवं द्वन्द्वसमासः द्विवचने प्रयोगः रजश्च तमश्च रजस्तमसि रजोगुणं तमोगुणञ्च अभिभूय अर्थात् अधः कृत्वा आक्रम्य आविर्भावः उद्रेकः आविर्भावः उपरि आगमः उपरि प्रकाशनम् आविर्भावः सत्त्वोद्रेकः यदा जातः तदा सत्त्वगुणः चित्ते प्रधानतया तिष्ठति रजोगुणः तमोगुणश्च एतेन सत्त्वगुणेन आक्रान्तौ भवतः अभिभूतौ भवतः अधःकृतौ भवतः यदा कस्यचित् जनस्य चित्ते क्रोधः उत्पन्नः अस्ति तदा सत्त्वगुणं तमोगुणञ्च आक्रम्य रजोगुणः स्थितः अस्ति इति वक्तुं शक्यते निद्रा भवति यदा जाड्यं भवति अथवा बहु कन्फ्यूषन् भवति तत्र सत्त्वगुणं रजोगुणञ्च आक्रम्य तमोगुणः अस्ति गुणत्रयं तु वर्तते एव किन्तु अप्रधानतया भवति गुणद्वयम् एकः गुणः उच्चस्तरे तिष्ठति प्रधानो भूत्वा तिष्ठति आविर्भूतः तिष्ठति सत्त्वोद्रेकः
सत्वगुणस्य आविर्भावः, सत्वगुणाविर्भावः रजोगुणं तमोगुणञ्च अभिभूय भवति, तद् आक्रम्य तद् अधःकृत्वा भवति। यथा पूर्वकाले आसीत्, एकः राजा अस्ति चेत् तम् अधः कृत्वा अपरः तत् आक्राम्यते स्म। पाकिस्तान् मध्ये इदानीं चलति तथैव, नवाज शरीफ स्थानतः गच्छतु इति केचन स्ट्रैक् कुर्वन्तः सन्ति। नवाज शरीफम् अविभावयितुम् इच्छन्ति अन्ये जनाः, तत् स्थानम् आक्रान्तुम् इच्छन्ति। तथैव सत्त्वगुणः अन्यगुणद्वयम् आक्रम्य चित्ते व्यापकतया तिष्ठति, तदा सात्विकता अनुभूयते चित्ते, कोमलता, प्रसादः, करुणा, सान्त्वनं, समाधानम्, एकाग्रता, सुखम्, आनन्दः, ज्ञानं, स्पष्टप्रतिपत्तिः, सत्त्वस्य एव कार्यं। तदा चित्तं चञ्चलं न भवति, चित्तविक्षेपकारकः गुणः रजोगुणः। रजोगुणः कार्यं करोति चेत् चित्तम् इतस्ततः बहुत्र गच्छति। विक्षेपकारकः रजोगुणः। चलनशीलः गुणः रजोगुणः। स्थितितः विचालयति, अत एव सृष्टिप्रवर्तकः गुणः रजोगुणः इत्युक्तः। स्थितितः विचालयति, अस्माकं तथैव भवति, पठनं कुर्मः चेत् एवं पठामः, तत् किं जातं, तत् किं जातं, ओ ह्यः एवं जातं, ह्यः सः तथा उक्तः, वर्षद्वयात् पूर्वम् उक्तमपि स्मर्यते। एवमस्माकं मर्कटवत् इतस्ततः चालयति। मर्कटः चाञ्चल्ये बहु प्रसिद्धः, वानरवत् चञ्चलः प्रायः न स्यात् कोऽपि, यतो हि एकस्मिन् क्षणेपि तूष्णीं स्थातुं न अर्हति। अस्माकं मनः अपि तथैव, अतः मनः मर्कटेन उपमीयते। मनः प्रतिक्षणं संस्कारानुगुण्येन कार्यं करोति, तत् दर्शनशास्त्रे प्रतिक्षणं संस्कारानुगुण्येन कार्यं करोति। तत् कार्यं कदाचित् इष्टं, कदाचित् अनिष्टम्। तूष्णीं स्थातुं कः शक्नोति, शक्नोति वा भवान् तूष्णीं स्थातुं? किमपि भवतु, एवं करोतु, एवं पश्यतु, सः हस्तम् अत्र स्थापितम्, कुत्रचित् किमपि स्पन्दनं भवति, नेत्रे वा, मुखे वा, हस्ते वा, प्रतिक्षणम् एवं किमपि भवति। संस्कारः तथा बलीयानस्ति। मर्कटः अपि तथैव, मर्कटः वृक्षे तूष्णीं स्थातुमेव न शक्यते, प्रतिक्षणं तस्ततः बहु पश्यति। चञ्चले चाञ्चल्ये प्रसिद्धः मर्कटः, चञ्चलं मे मनः कृष्ण प्रमाति बलवद्दृढं, तस्याहं निग्रहमन्ये वायोरिव सुदुष्करम्। कृष्णः किमुक्तवान् तदा? प्रश्नः एव सम्यक् नास्ति इति न उक्तवान्, त्वया प्रश्नः या कृतः, अयं प्रश्नः बहु सम्यक् अस्ति। असंशयं महाबाहो मनो दुर्निग्रहं चल, सत्यमस्ति त्वया उक्तम्। संस्कारः मनस्तः यदा अपगच्छति तदा चित्तं स्वयम् एकत्र तिष्ठति। संस्कारः यथा यथा वर्धितो भवति तथा तथा चित्तं चञ्चलं भवति। तस्मात् कर्मक्षयः एव आवश्यकः, संस्कारक्षयः। संस्कारक्षये सति चित्तमेव न तिष्ठति। यथा श्रीरामकृष्णेन उक्तं, पलाण्डोः एकैकमपि तत् आवरणं, कवर्,
निष्कासयामश्चेत् अन्तः न तिष्ठति परम् अत् केचन चिन्तयन्ति चित्तम् एकाग्रीकर्तव्यम् इति ते योगरहस्यं न जानन्ति ध्यानकर्तारः किं चिन्तयन्ति प्रथमं चित्तम् एकत्र स्थापनीयम् इति चिन्तयन्ति चित्तम् एकत्र स्थापनम् इति तु परिपक्वस्तरे उपदेशः प्रथमस्तरे न चित्तम् एकत्र नैव तिष्ठति कश्चिदेवं ब्रूयात् अग्निः सम्यक् ज्वलति अयं किञ्चित् शीतलीकरणीयः न भवति तत् अग्निः एव यदा शाम्यति तदा शैत्यं वायुतः स्वयं लभ्यते एवम् अस्माकं मनः यावत्पर्यन्तं तिष्ठति मनः अत्यन्तसंस्काराक्रान्तं यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं मनः एवम् एवम् एवं करोति यः चित्तम् एकाग्रीकर्तुमिच्छति सः चित्तं रक्षितुमिच्छति शास्त्रे बोध्यते चित्तं न रक्षणीयं चित्तं डिलिट् भवेत् प्रथमं चित्तमस्ति इति कारणादेव संसारबन्धः अस्ति अन्तःकरणोपाधि एव महान् क्लेशकरः अस्ति अस्माकम् अन्तःकरणोपाधि एव न स्यादात्मना तदा एव स्वरूपानुभवः भवति चित्तम् एकाग्रीकर्तुं यः इच्छति सः मनः संरक्षन् अस्ति चित्तं संरक्षति सः चित्तसंरक्षणं किमर्थम् संस्काराणाम् अपगमनेन चित्तं स्वयं स्थितं भवति संस्कारः अस्ति चेत् चित्तं स्थगयितुं न कोऽपि शक्नुयात् तथैव अभ्यासेन वैराग्येण च गृह्यते इत्युक्त्वा तथा न भवति तत् एकाग्रे बहवः तदेव पृच्छन्ति बहुत्र एकाग्रं न भवति चित्तं सहस्रसहस्रजन्मभ्यः कीदृशसंस्कारः सङ्ग्रहीतः भवता संस्कारराशि एव सङ्ग्रहीतः कर्मराशि एव सङ्ग्रहीतः चित्तविक्षेपकरा एव प्रक्रियाः क्रियन्ते एक्टिविटि तथैव भवति इदानीम् एकस्मिन् दिने ध्यानं कर्तव्यं चित्तमेकत्र न तिष्ठति इति वदति चेत् किं भवति बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते इति कथयति भगवान् एव एकत्र चित्तं तिष्ठेत् न भवति तथा महान् अभ्यासः आवश्यकः भवति कश्चित् वृद्धः समागत्य मया तेण्डुल्कर्वत् बेटिङ्ग् कर्तुं न शक्यते इदानीं बेट् गृहीतः तत् न भवति एकाग्रं चित्तम् इति कान्सेप्ट् तत् उन्नतस्तरीयः एव कर्मयोगः तत् आरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते योग आरोहणपर्यन्तं कर्माचरणं चित्तमहं तत्रैव स्थापयामि इति यः इच्छति तत् न भवति अवश्यं न भवति सात्विकं भवेत् चित्तं सात्विकं भवेत् यदा सात्विकं भवति तदा स्वयं तथा भवति स्वयमेव यथा जलं घनीभवति तदा ऐस् भवति खलु तदा तस्य शैत्यं स्वतः सिद्धं तत्र ऐस् अस्ति किन्तु ऐस् बहु हीट् अस्ति यत् कथञ्चित् वयं फ्रिज् मध्ये स्थापयित्वा कूल् कुर्मः इति तु नास्ति ऐस् अवस्था अस्ति चेत् तत्र शैत्यं स्वतः सिद्धं स्वभावः तथा एवमेव सत्त्वमयं मनः एकाग्रं स्वयं भवति नो चेत् अनेकाग्रम् एकाग्रशब्दस्य अर्थमपि गृह्णन्ति अग्रं नाम अन्तभागः इदानीं मया इत्थं क्रियते चेत् नाना अग्रभागा उत्पन्ना एवम् अस्माकं चित्तम् एक अतः अत्र अङ्कुरः उत्पद्यते विचारस्य अत्र अङ्कुरः सर्वत्र अङ्कुरः उत्पद्यते द्वितीयवर्गः चल समाप्तः तृतीयवर्गः मध्याह्ने तदा एवमेव किमपि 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 चिन्त्यते बहवः अग्राः उत्पद्यन्ते अनेकाग्रं चित्तम्
एकाग्रम नाम एक अग्रभाग एकांत शब्द प्रयोग क्रिय सांख्यशास्त्र एकांतम चित्त एकांते सह तिष्ठति इत्युच्यते एकांते तिष्ठति नाम एकस्मिन्नेव लक्ष्ये विषये वा मनः यस्य तिष्ठति सः एकांते तिष्ठति एकांते तिष्ठति नाम संप्रति किं जातमस्ति एलान तिष्ठति एलान स्थित्वा तस्य सहस्रशः चिन्तनानि उत्पद्यन्ते चेत् एकांतः न भवति सहस्रजनानां मध्ये स्थितः अपि एकस्मिन् अर्थे यदि स्थितः एकांते स्थितः इत्यर्थः एकान्तशब्दस्य तथा एकस्मिन् अर्थे एव चित्तस्य अग्रभागः चित्तं स्थितं भवति सत्त्वगुणाविर्भावः भवति रजस्तमसि अभिभूय आविर्भावः सत्त्वोद्रेकः तत्र हेतुः तथाविध अलौकिक काव्यार्थ परिशीलनम् सत्त्वोद्रेकस्य किं कारणम् अलौकिक काव्यार्थ परिशीलनमेव कारणम् अलौकिक काव्यं लौकिकवाक्यवत् कविवाक्यं न भवति तदेव तस्य काव्यस्य अलौकिकत्वम् जगन्नाथपण्डितः लोकोत्तरत्वं नाम किम् अलौकिकत्वं नाम किम् इति प्रश्ने सति उक्तवान् अयं सहृदय हृदयसाक्षिकः आन्तरो धर्मः इत्युक्तवान् सहृदय हृदयसाक्षिकः भवति कथम् इति वक्तुं न शक्यं काव्यस्य लोकोत्तरत्वं कीदृशं तत् सहृदयसाक्षिकः सहृदय हृदयसाक्षिकः धर्मः सहृदय हृदयमात्रवेद्यः कश्चित् धर्मः वक्तुं न शक्यं यथा लोके प्रसिद्धमेव अस्ति मधुरगुणः पदार्थेषु वर्तते खाद्यपदार्थेषु केषुचित् मधुरगुणः कीदृशः इति प्रश्ने सति व्याख्यातुं शक्नोति वा भवान् वन् पेज् व्याख्यातु बहु मास्तु वन् पेज् ग्रन्थः मास्तु मधुरगुणः कीदृशः इफेक्ट् मास्तु तस्य इफेक्ट् एवमस्ति इत्यादिकं मास्तु तस्य परिणाममस्ति अस्माकं यत् हीट् इत्यादिकं भवति देहे तस्य शमनं मधुरस्य गुणः देहे किञ्चित् कूल्नेस् उत्पादयति तद् मम न आवश्यकं मधुर ति टेस्ट् तत् कीदृशम् इदानीम् आहारभक्षकः यः अस्ति तत् भक्षकहृदयसाक्षिकः धर्मः अयं हृदयमेव तत्र साक्षि तत्र वाक्प्रयोगः न भवति एवमेव सहृदयहृदयसाक्षिकः धर्मः काव्यस्य लोकोत्तरत्वं सहृदयास्तु अनुभवन्ति काव्यवाक्यानि यानि भवन्ति एतानि वाक्यानि व्यावहारिकवाक्येभ्यः अत्यन्तं पृथग्भूतानि विलक्षणानि डिफरेण्ट् इति जानन्ति जगन्नाथपण्डितः लक्षणनिरूपणे शूरः जगन्नाथपण्डितवत् संस्कृते पण्डिताः न्यूनाः सन्ति विरलाः सापि अत्र लक्षणं न उक्तवान् जगन्नाथपण्डितः बहु शूरः जगन्नाथग्रन्थः द्रष्टव्यः कथं शास्त्रग्रन्थः भवेत् कथं निरूपणं भवेत् इत्यत्र एकं मोडल् भवति जगन्नाथपण्डितः एवं कैयटस्य व्याख्यानं व्याकरणं रमणीयव्याख्यानं भवति स्पष्टता तत्र बहु वृद्धिरपि न भवति संक्षेपः अपि न भवति स्पष्टं बुद्धिजीविनां वाक्यादिवत् न भवति
लोचनकाराद किञ्चित् बुद्धिजीविनां वाक्यं कुर्वन्ति। शास्त्रवाक्येषु अतीव काव्यमयप्रयोगः क्रियते चेत् उचितं न भवति। शास्त्रं शास्त्रवत् भवेत्। शास्त्रग्रन्थो नाम यथार्थप्रतिपादकः एव भवेत्। तत्र काव्यमाध्यमेन प्रतिपादनं न कर्तव्यम्। लोचनकारादय तथापि कुर्वन्ति मध्ये केचन शास्त्रकाराः। आनन्दः अत्यन्तं जायते इति शास्त्रे वक्तव्यं। हृदयसमुद्रस्य सीमा एव अवगता एवं किमपि शास्त्रे तथा न वक्तव्यं। तदादृशं सर्वं जगन्नाथपण्डितेन शिक्षणीयम्। सहृदय हृदयसाक्षिकः धर्मः भवति लोकोत्तरत्वम्। एषः कथितवान् तस्य हेतुः अर्थात् सत्वोद्रेकस्य हेतुः। सत्वोद्रेकः सत्त्वगुणस्य आविर्भावः अस्माकं चित्ते कथं भवति, तस्य किं कारणं। तथाविध अलौकिक काव्यार्थपरिशीलनं। तथाविध इत्युक्तवान् तत् कीदृशमिति वक्तुं न शक्यं। तथाविध अलौकिककाव्यार्थपरिशीलनं हेतु कीदृशमिति वक्तुं न शक्यमिति कारणादेव तथाविध इति प्रयोगः। तादृश अलौकिककाव्यस्य यः अर्थः अस्ति तत्र प्रतिपादित अर्थः तस्य परिशीलनं सम्यक् अनुसन्धानं सत्त्वोद्रेके हेतुः। अखण्डः इति एक एव अयं विभावादि प्रकाश सुखचमत्कारकारकः। अखण्डः इत्यस्ति सत्त्वोद्रेकात् अखण्ड। अखण्डः एक एव अयं विभावादिः एक एव इत्यादि प्रकाशसुखचमत्कारात्मक। किमपि अत्र प्रिण्ट् मिस्टेक् अस्ति, किमस्ति भवतां। विभावादि रत्यादि इति भवेत् खलु, इत्यादि इति न दृश्यते। विभावादि रत्यादि प्रकाशसुखचमत्कारात्मकः। विभावः पुनः रत्यादिभावाः अनुभावादय अपि दृश्यन्ते। विभाव आदि इति शब्देन तेषां प्रकाश सुखचमत्कारात्मकः अखण्ड एव रसः। तत् अग्रे वक्ष्यते इति वदति, तस्य अर्थम् अग्रे कथयति, अग्रे निरूपयति। अत्र हेतुं वक्ष्यामः स्वप्रकाशत्वात् यद्यपि वक्षमाणरीत्या। हेतुं कथयन्ति तत् वक्षमाणरीत्या, सा रीतिः अग्रे वक्ष्यते। अस्मिन्नेव ग्रन्थे नेक्स्ट् अस्ति स्वप्रकाशः नाम कः, आनन्दः नाम कः अर्थः अत्र इति अग्रे वक्ष्यते। चिन्मयः इत्यस्ति अन्ते। चिन्मयः इति स्वरूपार्थे मयट्। मयट् प्रत्ययः विकारार्थे भवति, स्वरूपार्थे भवति। यथा स्वर्णेन निर्मितं किञ्चिदस्ति, यत् स्वर्णमयम् इति उच्यते, लोहमयं, विकारार्थे एव प्रयोगः, तेन तत् निर्मितं। स्वरूपार्थेपि मयट् प्रत्ययः। सर्वत्र शैत्यमेव अस्ति चेत् एतत् स्थलं शीतमयं, शीतमेव स्वरूपम् अस्य स्थलस्य।
यत् शीतमयं शैत्यमयं अत्र स्वरूपार्थे मयट् प्रत्यय चिन्मय तर्हि चित् नाम आत्मज्ञानम् आत्मज्ञानं कीदृशं भवति पुस्तकज्ञानवत् न भवति संवेदनरूपेण भवति फीलिङ्ग् विकारार्थे मयट् प्रत्यय क्रियते ज्ञानेन निर्मितम् विकारः नाम मूलस्थितितः परिवर्तनं विकारः मूलस्थितिं त्यक्त्वा अन्यरूपेण अस्माभिः स्वीक्रियते चेत् विकारः इति भवति यथा उत्पीठिका उत्पीठिका काष्ठस्य विकारः अथवा वृक्षस्य विकारः विकारः अनुकूलः अस्ति चेत् अस्माकं व्यवहारः सम्भवति प्रतिकूलः अस्ति चेत् वयं प्रत्यजामः विकारशब्दस्य अर्थः व्यत्यासः व्यत्यासः कथं मूलस्थितितः व्यत्यासः विकारः इति तत्र स्वरूपार्थे मयट् विकारार्थे मयट् प्रत्ययः क्रियते चेत् रसस्य ज्ञानमयत्वं न सिद्ध्यति ज्ञानैकरूपत्वं न सिद्ध्यति किन्तु अस्मदनुभवः तथा अस्मदनुभवः अस्माकं संवेदनेनैव अस्ति इदानीम् अहम् एतत् ज्ञापयामि वयं स्मः इदानीं कश्चन ग्रन्थः अप्रसिद्धः ग्रन्थः मया उच्यते पार्थसारथिमिश्रः श्रुतः अस्ति वा भवद्भिः पार्थसारथिमिश्रः कस्मिन् शास्त्रे आसीत् अयं कुत्र शास्त्रसम्प्रदाये अयं मीमांसाशास्त्रसम्प्रदाये आसीत् पार्थसारथिमिश्रः तस्य न्यायरत्नाकरः इति ग्रन्थः तार्किकग्रन्थः न मीमांसाग्रन्थः न्यायरत्नाकरः सः ग्रन्थः अस्माकं ग्रन्थालये अस्ति वा न वा इति अहं यदि पृच्छामि तर्हि भवान् किं वदति न ज्ञायते अस्ति वा न वा इति संशयः भवति इदानीं प्रश्नं पृच्छामि भवतः कदाचित् भवतः कदाचित् यदा कदापि वा भवतु सायङ्काले प्रातः मध्याह्ने यदा कदापि अहम् अस्मि वा न वा प्रश्नः अस्ति वा कदाचित् उत्पन्नः अस्ति वा अहम् अस्मि वा न वा अहं नाम भवान् एव उत्पन्नः वा कदाचित् भवतः कृते पङ्कजोऽहम् अहम् अस्मि वा न वा इदानीम् उत्पद्यते वा प्रश्नः कस्यचिदपि न उत्पद्यते असम्भवमेतत् अस्माकं प्रमाणस्य प्रश्नः अस्मद्भिन्नस्थले अस्माकं विषये प्रमाणप्रश्नः न भवति अहं केन प्रमाणेन सिद्धः प्रत्यक्षप्रमाणेन वा शब्दप्रमाणेन वा अनुमानप्रमाणेन वा न भवति प्रश्नः अयमेव स्वप्रकाशः स्वयं प्रकाशते प्रमाणान्तर अपेक्षा न भवति अत एव सर्वे एव वयं जिज्ञासामहे आत्मभिन्नपदार्थम् यतोहि अहमस्मि इत्यत्र तु किमपि नास्ति अस्माकं संशयः नास्ति तदेव अस्माकं चिन्मयत्वं वयं चिन्मया चिदेव ज्ञानं तत्र प्रकाशः अस्ति अस्माकं रसः चिन्मयः स्वप्रकाशः अत एव स्वप्रकाशः इदानीं चमत्कार इति शब्दस्य अर्थं विवृणोति चमत्कारः चित्तविस्ताररूपः विस्मयापरपर्यायः चमत्कारशब्दस्य अर्थः विस्मय अपरपर्यायः विस्मयम् इति यदुच्यते आश्चर्यं जायते विस्मयम् अद्भुतमेतत् इति
तस्यैव अन्य पर्याय शब्द चमत्कार यत्किंचित् गानम अथवा काव्यम अनुभूय अस्माभिः ओ अहो अद्भुतम अद्भुतम इति उच्यते अयमेव चमत्कार चमत् चमति नाम किंचित् प्रकाशते विराजते भाति इत्यर्थः प्रकाशते तथा आतपे दर्पणं स्थापयामश्चेत् किं भवति तत्र एवं चाकचक्यम् इत्युक्ते चाकचक्यं किञ्चित् शैनिङ्ग् उत्पद्यते एव चमत् चमति यदा पदार्थे तथा चाकचक्यं भवति ओ अद्भुतम् इति वदामः सः चित्तविस्ताररूपः सत्यं विस्मयः चित्तविस्ताररूपः विस्मयः यदा भवति तदा चित्तं विस्तृतम् इव अनुभूयते अवलोकयन्तु भवन्तः कदाचित् यदा विस्मयः भवति तदा चित्तं विस्तृतम् इव भवति यदा भयं भवति तदा चित्तं सङ्कुचितम् इव भवति यदा लज्जा भवति चित्तं सङ्कुचितम् इव अनुभूयते तर्हि अग्रे प्रवर्तितुमेव नैच्छति चित्तं विस्मये सति विकसितं भवति चित्तं विस्तृतं भवति चित्तविस्ताररूपः विस्मयापरपर्यायः एव चमत्कारः विस्मय एव इत्यर्थः तर्हि शिवसूत्रे अस्ति शिवसूत्रमिति भवन्तः कदाचित् न जानीयुः शिवसूत्रमिति ग्रन्थः अस्ति काश्मीरीयशैवसिद्धान्ते तत्र विस्मयो योगभूमिका इति एकं सूत्रं विस्मयो योगभूमिका प्रत्यभिज्ञाशैवसम्प्रदायः इति भवद्भिः कदाचित् श्रुतं स्यात् प्रत्यभिज्ञाशैवसम्प्रदाय इति कश्मीरदेशे अस्ति तत्र तत्सम्प्रदाये अन्तर्भूतः अयं ग्रन्थः शिवसूत्रं तत्र विस्मयो योगभूमिका योगभूमिकायां योगस्य भूमिका यदा सिद्धा जाता तदा योगिनः अन्तःकरणे अत्यन्तं विस्मयः भवति विस्मयो योगभूमिका अत्यन्तं एकाग्रीभूतं चित्तमेव अत्यन्तं सुखं यदा प्राप्नोति तदा एव विस्मयम् अनुभवति बाह्यपदार्थतः न अन्तः एव विस्मयम् अनुभवति हिमालयं दृष्ट्वा विस्मयमनुभवति चेत् भिन्नम् अन्तः एव विस्मयमनुभवति विस्मयो योगभूमिका दत्तस्तवराजे श्रीधरस्वामिभिः उक्तम् अहो सुखम् अहो सुखम् अहो शास्त्रम् अहो शास्त्रम् अहो गुरुरहो गुरुः यदा आत्मज्ञानं प्राप्नोति शिष्यः तदा अहो मोक्षः अहो मोक्षः इति वदति अहो शास्त्रम् अहो शास्त्रम् अहो सुखम् अहो सुखम् अहो गुरुः अहो गुरुः गुरुः वस्तुतः स्वयं ब्रह्मवस्तु एव ओ मत्पुरस्तात् स्थितः गुरुः ब्रह्मवस्तु वस्तुतः तदा सः विस्मितो भूत्वा एवम् उद्गिरति इत्यस्ति तैत्तिरीयेऽपि अस्ति हा ऊहावस्ति खलु सामगानम् इति स्वीक्रियते आश्चर्योद्गारः चमत्कारः केचन जनाः मया दृष्टा यत्किञ्चित् भवति चेत् बहु आश्चर्यमिति वदति तथा न तादृशं न गृह्यते यत्किञ्चित् वर्णयेत् चेत् आश्चर्यपूर्वकमेव वर्णयेत् एवं गतवान् एवं बस् यानम् आगतम् तथा तु न भवति ईदृशम् अन्तःकरणे भवति तत् प्राणत्वं च अस्मत् वृद्धप्रवितामः सहृदयगोष्ठी गरिष्ठ कविपण्डितमुख्य श्रीमन्नारायणपादैरुक्त सामान्यमेव नास्ति एतत्
चमत्कार प्राण इत्युक्तवान् कारिकायां लोकोत्तर चमत्कार प्राण रसः लोकोत्तर चमत्कार प्राण तत् मम वृद्ध प्रपितामह पिता पितामह प्रपितामह प्रपितामह वृद्ध इति शब्दः कथमन्वयति इति न ज्ञायते तो हि प्रपितामहस्य पिता वृद्ध प्रपितामह इति वा अथवा वृद्धश्च असौ प्रपितामह इति वा न ज्ञायते वृद्ध वृद्ध प्रपितामह स्यात् तथा एव अर्थः मया उच्यते सर्वदा वृद्धप्रपितामहः नाम प्रपितामहस्य पिता इति तु सम्यक् पिता पितामहः वृद्धप्रपितामहश्च श्राद्धे तु त्रयाणामेव करणम् पितुः पितामहस्य प्रपितामहस्य च भवति पितृभ्यां पितामहाभ्यां प्रपितामहाभ्यां इति शास्त्रे उच्यते पिता माता पितृभ्यां वृद्धप्रपितामह सहृदय अयं वृद्धा सामान्य सहृदय गोष्ठी गरिष्ठ सहृदयानां गोष्ठ्याम् अयम् अत्यन्तं श्रेष्ठ गरिष्ठ पुनः कवि पंडित मुख्य केवलम् अयम् ऑडियंस मध्ये न अन्तर्भवति सहृदय गोष्ठी गरिष्ठश्चेत् ऑडियंस मध्ये अन्तर्भवेत् केवलं तथा एव न कवीनामपि मुख्य पंडितानामपि मुख्य मुखे भवः मुख्यः अग्रे तिष्ठति इत्यर्थः कवीनां पण्डितानां मध्येऽपि अयम् अत्यन्तं गणनीयः अस्य नाम श्रीमन्नारायण श्रीमन्नारायणपादैः पादशब्दः गौरवार्थे प्रयुज्यते शङ्करभगवत्पादाः पादशब्दप्रयोगे सति शब्दः बहुवचने एव भवेदित्यस्ति नारायणपादः इति न वक्तव्यम् नारायणपादाः शङ्करभगवत्पादः इति न वक्तव्यम् पादाः तैः उक्तं तेषां ग्रन्थ तदाह धर्मदत्तः स्वग्रन्थे नारायणपादैः उक्तं यदस्ति तत् नारायणपादस्य ग्रन्थः दर्पणकारस्य कृते न लब्धः तर्हि नारायणपादमहोदयस्य ग्रन्थः या सः ग्रन्थः धर्मदत्तेन परिशीलितः धर्मदत्तः इति कश्चन पूर्वपण्डितः तेन सः ग्रन्थः परिशीलितः सः किं कृतवान् नारायणपादेभ्यः पादैः इत्थमुक्तम् इति स्वग्रन्थे कोटिङ्ग् कृतमस्ति तदुपलभ्यते केचन ग्रन्थाः तथा सन्ति अद्य लुप्ताः सन्ति यथा काव्यकौतुकं ग्रन्थाः न लभ्यते काव्यकौतुकस्य श्लोकाः अन्यान्यग्रन्थेषु उद्धृताः लभ्यन्ते तथा एवं कोटिङ्ग् तदाः धर्मदत्तः स्वग्रन्थे रसे सारश्चमत्कारः सर्वत्राप्यनुभूयते रसे सारः नाम चमत्कार एव तच्चमत्कारसारत्वे सर्वत्राप्यद्भुतो रसः चमत्कारसारः एव सर्वत्र अस्ति इति यदा स्वीक्रियते तदा सर्वत्र रसे अद्भुतरसः अस्ति इति तु स्पष्टं शृङ्गारेऽपि चमत्कारः करुणेऽपि चमत्कारः शान्तेऽपि चमत्कारः रौद्रेऽपि चमत्कारश्चेत् सर्वत्र अद्भुतरसः तिष्ठति अद्भुतरसः इति एकः रसः सर्वत्राप्यद्भुतो रसः तस्मात् अद्भुतमेवाह कृती नारायणो रसम्
कृति नाम विद्वान पंडित विद्वान उपस्थित दोषज्ञ संसुदी कोविदो बुध धीरो मनीषी ज्ञ प्राज्ञ संख्यावान पंडित कवि धीमान सूरी कृति कृष्टि कृति पंडित कृति शब्द से नाना अर्थ भाग्यवान पुण्यशाली इत्यादि अर्थ भी सन्ति कृति वयम तत्वान्वेषात् मधुकर हतास्त्वं खलु कृति अत्र कृति शब्द विद्वान इत्यस्मिन् अर्थे अद्भुतम् एव आह रसः नाम काव्ये अद्भुत रस एव न शृंगारः न करुणः इति नारायणपादैः उक्तं का एतस्य तात्पर्यं कथं गृह्यते रसे सारः चमत्कारः इति नारायणपादैरपि उक्तं।